श्रीकृष्ण परब्रह्मणे नमः। आदप्रथमोऽध्यायः। अर्जुन विषादयोधः। धृतराष्ट्रोवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः। मामका पाण्डवश्चैव इमा कुर्वता सञ्जय। सञ्जयोवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनः सदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्यतां पाण्डुपुत्राणाम् आचार्यमगतिं च व्यूढं दुर्योधनः सदा तव शिष्येन धीमता अत्र सन्तु विशिष्टाये तानि हृदस्वितोत्तमः नायकामम सैन्यस्य सैन्यतं तान् ब्रवीमि ते भवन् भीष्मादेस्तर्मण्य तस्य समतिञ्जय वा अश्वत्थामा विकर्णस्य मदत्तीव दैव च अन्ये जीविता शस्त्रप्रहरणा सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीष्मादिरक्षितं पर्याप्तं तामेव भीष्मादिरक्षितम् अयनेषु च सर्वेषु यथा भावमवस्थिता भीष्ममेव विरक्षन्तु भवन्तु सर्व एव हि। तस्य सञ्जयेन हर्षणं गुरुवृत्तार्पितार्थः सिंहनादं विनोदस्य साकं दद्मुखतापवान्। ॐ शान्ति शान्ति शान्तिः।